नमस्ते भगिनी। नमस्ते भगिनी। अत्र 31तमं दशकं बलिदर्भहरणवर्णनं प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नजितरचयन् नञ्जलिं सञ्जगाद मत्तः किन्ते समभिलषितौ विप्रसूनो वदत्वं वित्तं भक्तं भवनमवनीव वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य पूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासितत्वं सर्वं देहीति दुनिहिदिते कस्य हास्यन्न वा स्यात् विश्वेशं मां त्रिपदमिह याचसे बालिशस्त्वं सर्वां भूमिव वृणु किममुनेत् यालपत्वां सदृप्यन् यस्मादर्पात्रिपदपरिपूर्त्यक्ष्मः क्षेपवादान् बन्धन् चासा दत्तर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नाभितुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामेऽथतोऽयं दैत्यासार्यस्तव खलु परीक्षार्थिनः प्रेरणार्थं मामादेयं हरिरयमिति व्यक्तमेवाभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं सकलमपि स प्रार्पयतोयपूर्वं निस्सन्देहन्दिति कुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुर्ऋषयः सामराः पुष्पवर्षं दिव्यं रूपं तव च ददितं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृधदवधीकृत्य विश्वाण्डभाण्डं त्वत्पादाग्रन्निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो यैरसि च धनभूत्यज्वलौ विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते खेचरैरुत्सवेऽस्मिन् भेरीनिघ्नन् भुवनस्मचरज जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मा यौ वसति पुरतो यद्वशात् प्राग्जिता स्मः किवो युद्धैरिति बलिगिरा तेथ पातालमापुः पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तार्तीयीकन् दिश मम पदं किन्न विश्वेश्वरोऽसि
पादं मूर्ध्नि प्रणय भगवन् नित्यकम्बौ वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीत्वां दर्पोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वञ्च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तं विप्रैः सन्तानितमखवरः पाहि वातालयेश नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते. Uttamam Bhagini, Uttamam Bhagini. A couple of places. I think once you read it a couple more times, the flow will come very easily with the ragam. The second pada, 1 and 2. Can you say that in the Bhagini? The first, both are combined. So, तामक्षीणां बलिगिरमुपाकर्ण्य Mupa, Dirgha, take it as a Dirgha. Then you can able to say it completely. Tamaksheenam balikiramupa karnya karunya purnop. All the Dirgha, make it as a little more Dirgha, so you could able to get your breath. Continuously I can chant. One more time, so start from that. Tamaksheenam बलिकिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं Samayitmana, you can take a break there. शमयितुमना दैत्यवंशं प्रशंसन्. Yeah. तामक्षीणां बलिकिरमुपा कर्ण्यकारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन्. So Dirgha, make it as a Dirgha, so you get a little bit easier. 31. Can I repeat it once again, Bhagini? You were saying it correct, Bhagini. Okay. Just the Dirgha, you take it Dirgha, so you won't, you feel, when you get more words more fluently, you take it with a raga. Okay. It will come with the flow. Whenever the 2-1, Dirgha, take it Dirgha. Even Pu also Dirgha. Purno. So you take, you take it a little bit Dirgha, so you get a little bit Purno. Yes. So make it much easier. 31 to 3, Bhagini. 31? 3. Sorry. 3.3. I know why I said 3. 3.3. यस्मादर्पात् त्रिपदपरिपूर्त्यक्षमहक्षेपवादान् बन्धन् च भगमदतर्होऽपि गाढोपशान्त्यै. Okay. 5.3, Bhagini. 5.3. विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं. Patyaya. Now you made it correctly. And yeah. Okay. What is it? 10.2, Bhagini. दैत्य सिद्धोसि पुण्य. 10.2 दैत्य very good. 10.2 Bhagini. लोकस्तेस्तु त्रिदिव विजयी वासवत्वञ्च पश्चात्. Same thing, Vijayi Dirgha. Vijayi Dirgha. Other than that, all the wordings are like splitting, everything is correct, Bhagini. Dhanyavad. Thank you. Dhanyavad. Namaste, Bhagini. नमस्ते भगिनी. अथ एकत्रिंशत्तमं दशकं पलितर्पहरणवर्णनं प्रीत्या तैतस्तव तनुमः प्रेक्षणात् सर्वतापि त्वामारात्यन् अजितरचयन्नञ्जलिं सञ्जगाद. मत्तः किं ते समभिलक्षितौ विप्रसूनो वदत्वं
विक्तं भक्तं भवनमवनी वापि सर्वं प्रतास्ये तामक्षीणापलिकिरमुपाकर्ण्यकारुण्यपूर्णोऽप्यस्योत्सेकं समयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासि तत्त्वं सर्वं देहीति तु निगदिते कस्य आस्यन्यवास्यात् विश्वेशं तिरिपदमिग कीयाचसे पालिचस्त्वं सर्वां भूमिं वृणुकिममुनेत्यालपत्वां सतृभ्यन् यस्मात्तत्पातिरिपदपरिपूर्त्ययक्षमः क्षेपवातान् बन्धं चासावगमदत्तदर्होऽपि काडोब शान्त्यै पादत्रया यदि न मुदितो विष्टपैर्नापि तुष्येत् युत्युक्तेऽस्मिन् वरद भवते तादुकामेदतोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिन प्रेरणार्थं मामातेयं हरिरयमिति व्यक्तमेवापभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्ध्यावल्या निजतयितया तत्तपाप्यायतुभ्यं चित्रं चित्रं सकलमपि स प्राप्ययत्तोय पूर्वम् निस्सन्देहन्तिदि कुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुसुऋषयः समारा पुष्पवर्षं दिव्यं रूपं तव च तदितं पश्यता विश्वभाजाम् उच्चैरुच्चैरवृदतवती कृत्य विश्वाण्ड भाण्डम् त्वत्पादाक्रन्निजपदगतं पुण्डरीकोद्भवेसौ कुण्डीतो यैरचिचत पुनात् यज्वलौ विश्वलोकान् हर्षोत्कर्षासु बहुननृते केसरैरुत्सवेऽस्मिन् वेरिन्निघ्नन् भुवनमजरज्जाम्बवान् भक्तिशाली तावत् तैत्यात्वनुमदिमृते भर्तुराप् रक्तयुक्ताः देवो भेदै बहुदनुचरै सङ्कता भङ्गमापन् कालात्मायौ वस्ति पुरतो यत्वशात् प्राग्जिता स्मः किवो युद्धैरिति पलिकिरा तेद पातालमापुः पाशैर्बत्तं पदकपदिना दैत्यमुच्चैरवादीः तार्तीकन्दिश मम पतं किं न विश्वेश्वरोऽसि पादं मूर्तिनि प्रणय भगवन् इत्यकम्भौ वदन्तं प्रह्लादस्तं स्वयमुपकतो मानयन्नस्तवित्वाम् तत्पोचित्तै विगिदमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्ते स्थितिरिदिव विजयी वासवत्वंश पश्चात् मत्सायुज्यं पजस पुनरित्यन्वगृह्णा पलिन्तं विप्रै सन्धानिदमकवर पागि वातालयेश नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते नमस्ते भगिनी उत्तमं भगिनी இது Mahapranas you have to make sure little bit stress on the Mahaprana भगिनी overall the cha CH வர இடத்துல you are not saying it correctly भगिनी the flow ல வந்து you are making mistake cha shankara sha these two consistently I noticed flow la vande you are making mistakes just practice on it 8.3 can you say it one more time Bhagini
8.3, yeah. कालात्मायौ वसति पुरतो यत् वशात् प्राग्जिता स्मः. 9.3 and 4 actually. Yeah. Go ahead and do that. पातं मूर्तनि प्रणय भगवन्. मूर्धनि கிடையாது. Da, not a full da. मूर्ध्नि. मूर्ध्नि प्रणय भगवन् इत्यकम्पौ वदन्तं प्रह्लादस्तं स्वयमुपकतो मानयन्नस्तवित्वाम्. Okay. The chakara as well as sha. Okay. So you have to practice on it. But most of the time you didn't miss the letters. Yeah, okay. Only one place I saw in the flow you made a mistake, but it is one. You probably look like you practice with your teacher. Okay. No, did you for this big chapter? No, I told you, no, she is not. She says she's sleeping early. But now I found my Bhagavad Gita teacher. She has also come to US now. I will ask her whether she will give practice to me. Okay. Okay. Thank you. Dhanyavad. Namaste, Bhagini. अथ 31तमं दशकं बलिदर्पहर्णवर्णनम् प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात्तं सर्वथापि त्वामाराध्यन्नजितरचयन्नञ्जलिं संजगाद मत्तः किन्ते समभिलषितौ विप्रसूनो वदत्वं वित्तं भक्तं भवनमवनी वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्यकारुण्यपूर्णो व्यत्सोत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थया मासि तत्त्वं सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मान् त्रिपदमिह कियाचसे बालिशस्त्वं सर्वां भूमिवृणु किममुने नैत्यालपत्वां सदृप्यन् यस्मादर्पात् त्रिपदपरिपूर्त्यक्षमः क्षेपवादान् बन्धं चासावगमदतदर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामेथ तोयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणात्तं मामादेयं हरिरयमिति व्यक्तमेवा बभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्यां येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं सकलमपि सप्रार्पयत्तोय पूर्वम् निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणन्तत् व्यातन्वाने मुमुचुरुषयः सामराः पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृधदवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रन्निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो यैरसि च दपुना
द्यज्जलौ विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते खेचरैरुत्सवेऽस्मिन् भीरन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तृरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायौ वसति पुरतो यद्वशात् प्राग्जिता स्मः किवो युद्धैरिति बलिगिरा तेऽथ पातालमापुः पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तातीर्यीकन् दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पौ वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन् नस्तद्वित्वाम् दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्ते स्तुत्रिदिव विजयी वासवत्वञ्च पश्चात् मत्स्यायुज्यं भज च पुनरित्यन्वगृह्णा बलिन्तं विप्रैः सन्तानितिमखवरः पाहि वातालयेश नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते. Third, I think because of your breathing, 1 and 2, the second, there was a little bit breathing one. Sarvam bhumim vrunu kimamuni tyala patvam sadripyan. Oh, no. Third, okay. Third, sorry. 2, 1 and 1.2, it's a little bit one, but I think once your breathing is better, you will do good. So I didn't find any mistakes. 1 and 2 is combined. Okay, I'll do it. 2, 1 and 2. 1 and 2. But you do it later on, Bhagini. You didn't find it, but you took a breathing. That's I understand. 7, 2 and 4, Bhagini. 7.2, 7.4. कुण्डीतो यैरसि च दपुनाद्यज्जलौ विश्वलोकान्. Okay. 4. भेरीनिघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली. Okay. You made some flow, you made a mistake before. 10.4, Bhagini. 10.4. विप्रैः सन्तानितमखवरः पाहि वातालयेश. Yeah, it is niti, something like that. It came out in the flow. Other Dhanyawad, Bhagini. Next week, Bhagini, we'll have like 32, 33. They are small, no? We can have